आद्यं निजहम् आरोहं नुतरं निवं रद्रोहं नमसूय हरिमालं जनाशय शुके शुभे हरिमालं रोगणा अश्रोहाय द्रवे शुभे हरिमालं निदध्मसे उदगादयम् आदित्यो विश्वेन सहसा सह द्युषन्तं मह्यं हृदयं मोहं द्युषकेन तम् ॐ मित्राय नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् ॐ रवे नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् ॐ सूर्याय नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् ॐ नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् ॐ हिरण्यगर्भाय नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् ॐ आदित्याय नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् ॐ भास्कराय नमः एकं द्वे त्रीणि चत्वारि पञ्चः षट्ः सप्तः अष्टः नवं दशम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिव्याकर नमस्तुभ्यं प्रभाकर नमस्तुभ्यं आदितस्य नमस्काराय पूर्वदिने जन्माशेषु दाने प्रभोपतायते ॐ शान्ति शान्ति शान्ति।